श्रीमद् रामायणे अरण्यकाण्डे अथ 15 सर्गः। ततः पञ्चवटीं गत्वा नानाव्याळमृगायुताम् उवाच भ्रातरं रामः सौमित्रीं दीप्ततेजसम् आगताः स्म यथोदिष्टममुं देशं महर्षिणा अयं पञ्चवटी देशः सौम्यपुष्पितकाननः सर्वतश्चार्यतां दृष्टिः कानने निपुणो ह्यसि आश्रमः कतरस्मिन्नो देशे भवति सम्मतः रमते यत्र वैदेही त्वमहं चैव लक्ष्मणा तादृशो दृश्यतां देशः सन्निकृष्टजलाशयः वनरामण्यकं यत्र स्थलरामण्यकं तथा सन्निकृष्टं च यत्र सा समितुष्पुष्पकुशोदकम् एवमुक्तस्तु रामेण लक्ष्मणः संयताञ्जलिः सीतासमक्षं काकुत्स्थमिदं वचनमब्रवीत् परवानस्मि काकुत्स्थ त्वयि वर्षशतं स्थिते स्वयं तु रुचिरे देशे क्रियतामिति मां वद सुप्रीतस्तेन वाक्येन लक्ष्मणस्य महात्मनः विमृशन् रोचयामास देशं सर्वगुणान्वितं सतं रुचिरमाक्रम्य देशमाश्रमकर्मणि हस्ते गृहीत्वा हस्तेन रामः सौमित्रीमब्रवीत् अयं देशः समः श्रीमान् पुष्पितैस्तरुभिर्वृतः इहाश्रमपदं सौम्य यथावत् कर्तुमर्हसि इयमादित्यसङ्कासैः पद्मैः सुरभिगन्धिभिः अदूरे दृश्यते रम्या पद्मिनी पद्मशोभता यदाख्यातमगस्त्येन मुनिना भावितात्मना इयं गोदावरी रम्या पुष्पितैस्तरुभिर्वृता हंसकारण्डवाकीर्णा चक्रवाकोपशोभिता नातिदूरे न चासन्ने मृगयूथनिपीडिताः मयूरनादिता रम्या प्रांशवो बहुकन्दराः दृश्यन्ते गिरयः सौम्यफुल्लैस्तरुभिव्रावृताः सौवर्णैराजतैस्ताम्रैर्देशे देशे च धातुभिः गवाक्षिता इवा भान्ति गजाः परमभक्तिभिः सालैस्तालैस्तवालैश्च खर्जूरपनसाम्रकैः निवारैस्तिमिसैश्चैव पुन्नागैश्चोपशोभिताः च्यूतैरशोकैस्तिलकैश्चम्पकैः केतकैरपि पुष्पगुल्मलतोपेतैस्तैस्तरुभिराभिरुताः चन्दनैः स्पन्दनैर्दीपैः पार्णासैर्लिकुचैरपि दवास्वकर्णखदितैः खदिरैः समीकिं सुकपाटलैः इदं पुण्यमिदं मेध्यमिदं बहुमृगद्विजम् इह वत्सामि सौमित्रे सार्धमेतेन पक्षिणा एवमुक्तस्तु रामेण लक्ष्मणः परवीरः अचिरेणाश्रमं भ्रातुश्चकार सुमहाबलः पर्णशालां सुविपुलां तत्र सङ्घातिं मृत्तिकां सुस्तम्भां मष्करैर्दीर्घैः कृतवंशां सुशोभनां समीशाखाभिरास्तीर्यत्तृढपाशावपासितां कुशकाससरैः पर्णैः सुपरिश्चादितां तथा समीकृततलां रम्यां चकार लघुविक्रमः निवासं राघवस्यार्थे प्रेक्षणीयमनुत्तमम् सकसा लक्ष्मणः श्रीमान् नदीं गोदावरीं तदा स्नात्वा पद्मानि चादाय सफलः पुनरागतः ततः पुष्पबलं कृत्वा शान्तिं च स यथाविधिं दर्शयामास रामाय तथाश्रमपदं कृतम् सतं दृष्ट्वा कृतं सौम्यमाश्रमं सीतया सह राघवः पर्णशालायां हर्षमाकारयद्पुरुषम् सुसंकृष्टपरिष्वच्य बाहुभ्यां लक्ष्मणं तदा अतिस्निग्धं च गाढं च वचनं चेदमब्रवीत्
प्रीतोऽस्मि ते महत्कर्म त्वया कृतमिदं प्रभो प्रदेयो यन्निमित्तं ते परिष्वङ्गो मया कृतः भावग्नेन कृतज्ञेन धर्मज्ञेन च लक्ष्मण त्वया नाधीन धर्मात्मा न संवृतः पिता मम एवं लक्ष्मणमुक्त्वा तु राघवो लक्ष्मीवर्धनः तस्मिन् देशे बहुफले न्यवसत्सु सुखं वसी कञ्चित् कालं स धर्मात्मा सीतया लक्ष्मणेन च अन्वास्यमानो न्यवसत् स्वर्गलोको लोके यथा मरः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 15 सर्गः।